ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇದು ತುಂಬಾ ಅಪರೂಪಕ್ಕೆ ಬರುವ ಶುಕ್ರವಾರ ಏಕೆಂದರೆ ಇವತ್ತು ಶುಕ್ರವಾರದ ದಿನ ಚೌತಿ ಬಂದಿದೆ ಮತ್ತು ವೃದ್ಧಿಯೋಗವು ಬಂದಿದೆ ಈ ಕಾರಣದಿಂದ ನಾವು ಇವತ್ತು ಒಂದು ಅತ್ಯಂತ ಸುಲಭ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಇವತ್ತು ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ದೀರ್ಘಕಾಲದಿಂದ ಇದ್ದ ದರಿದ್ರತೆ ದೂರವಾಗುತ್ತದೆ ಸಾಲದ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಅದು ದೂರವಾಗುತ್ತದೆ ವ್ಯಾಪಾರ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಸಮಸ್ತ ಪಾಪರಾಶಿಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಸರ್ವ ಕಾರ್ಯಗಳು ನಿರ್ವಿಘ್ನವಾಗಿ ಪೂರ್ಣಗೊಳ್ಳುತ್ತವೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಯಾವ ತರಹದ ಮಹಾತ್ಮರು ಸಿಗುವುದು ದುರ್ಲಭ ಅಂದರೆ ಕಷ್ಟ ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರೇ ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಬಹೂನಾಂ ಜನ್ಮನಾಮಂತೆ ಮಂತೆ ಜ್ಞಾನವಾನ್ ಮಾಂ ಪ್ರಪದ್ಯತೆ ವಾಸುದೇವ ಸಮಹಾತ್ಮಾಸು ದುರ್ಲಭಃ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಅನೇಕ ಜನ್ಮಗಳ ನಂತರ ಜ್ಞಾನಿಯು ನನ್ನನ್ನು ಹೊಂದುತ್ತಾನೆ ಅವನು ಇದೆಲ್ಲವೂ ವಾಸುದೇವನೆಂದೇ ಮನಗೊಂಡಿರುವನು ಇಂತಹ ಮಹಾತ್ಮನು ಸಿಗುವುದು ದುರ್ಲಭವು ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಶ್ರೀ ಗಣೇಶ ಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्म नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ गणे श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्म नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्म नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मीये नमः ॐ श्री नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः ॐ श्री गणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मी नमः ॐ श्री श्रीगणेशलक्ष्मीये नमः